हा, जय श्री कृष्ण ताई. जय श्री कृष्ण. करू ताई सुरुवात. हो हो, करा. हो हो. करा दादा सुरुवात. ओम विश्वम विश्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत भूतभृत भावो भूतात्मा भूतभावना भूतात्मा परमात्मा च अभक्मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽचर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्य पुष्कराक्षो महासनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुष्टष्टा सविष्टस्तविरो ध्रुवः अग्राह्य श्वासतकृष्णो लोहिताक्षप्रदर्दनः प्रभुतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदो प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधो मधुसूदनः ईश्वरी विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शक कृतघ्न कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभव संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धिः सर्वादिरुच्यतः वृषाकपिरमे आत्मा सर्वयोगी विनिश्रुतः वसुर्वसुमना सत्यस्तमात्मा संमितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिश्रुतिस्रवः अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्भानुर्विक्षक्सेनो जनार्दनः वेदो वेदविदौ व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्द्रष्टश्चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघशुचिदुर्दितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः स वैद्यो वैद्यः सदा योगी वीरः माधो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महा महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् अमे आत्मा महादृदृक् महेशासो मही भर्ता श्रीनिवास तथागतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरिचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्तुतपा पद्मनाभ प्रजापतिः अमृत्युः सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरा अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरार्या गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधिः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा विह सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः सम्प्रमर्दनः संवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुग् विभुः सत्कर्ता सत्कृतुः साधुर्जहन्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधना वृषा ही वृषभो विष्णुर्वृषपर्वा वृषायी वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदोषु
नैकरूपो बृहद्रूपः ओजस्तेजोदितिरप्रकाशात्मा प्रतापवान् रुद्रस्पक्षाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबन्धुः सुरेशः औषधे जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्थः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिखण्डी नौशोरुषः क्रोधः क्रोधकुत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रथितप्राणः प्राणदो वासुवानजः अपानं निधिरधिष्ठानम् अप्रमत्तप्रतिष्ठितः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर्आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शौरिशूरजनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो रवीन्द्राक्ष पद्मगर्भः शरीरभृत् महर्षिर्वृद्धो रुद्धात्मा महाक्षो गरुडध्वजः अतुलो शर्मो भीम समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महिधरो महाभागो वेगवानमिताशनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थानस्थानो ध्रुवः परर्दि परमपष्ट तुष्टपुष्टक्षुभेषणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषः प्राणद प्रणवपृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुसुदर्शनकाल परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुं प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री शमः श्याम समीहनः यज्ञयुज्यो महेशश्च क्रतुसत्रं सतां गतिः सर्वदर्शि विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतस्तुमकसूक्ष्म सुघोषस्तुगतस्तुरुत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः शोषो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृत् धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तनेमिः सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूद्भृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोम पुरुजित्पुरुषत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीयो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्यस्वभावो जितामृत्यप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतघ्नो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकूट महावराहो गोविन्दः सुषेणः कनकाङ्गदिः गुह्यो गभीरो घनो गुप्तचक्रगदाधरः वेदास्वाङ्गजितकृष्णो दृढः सङ्कर्षणोऽच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुदन्वाखण्डपरशुर्दारिणो द्रविणप्रदः दिविस्पृक् सर्वदुःखव्यासो वाचस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं भेषजं विशक्
संन्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गः शान्तिदस्रष्टा कुमुदकुलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमकृच्छ्वः श्रीवत्सवच्छा श्रीवास श्रीपति श्रीमतांवरः श्रीधर श्रीशत् श्रीनिवास श्रीपति श्रीविभावन श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयस् श्रीमाल्लोकत्रयाश्रयः स्वक्षसङ्गस्वदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा तत्कीर्ति छिन्न संशयाः उदीर्णः सर्वतः चक्षुर अनीश शाश्वत स्थिरा भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चित कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मित विक्रमः कालनेमिनिया वीरश् शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिया हरिः कामदेव कामपालक कामिकान्तकृतागमः अनिर्देशो वपुर्विष्णु वीरोऽनन्तो धनञ्जयः ब्रह्मणो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहवी स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णपुरहिता पुण्य पूर्णकीर्तिरणामयः मनोजवस्थितकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हवी सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदि श्रेष्ठ सन्निवास सुयामुनः भूता वासु वासुदेव सर्वासु निलयो नलः दर्पः दर्पतो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः ऐकोनैकः सवक्किं यत्तत्पदमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदिः वीरः विषमशून्यो धृताशीरचलच्छलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्यस् तत्तमेधाधराधरः तेजो रुषो दुदिधरः सर्वशस्त्रभूतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिचतुर्भावुश् चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश् चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरालया शुभांगो लोकसारंगत सुतंतु वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृताकर्मा उद्भव सुंदर सुंदो रत्ननाभ सुलोचनः अर्को वाजसन शृंगी जयंत सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दः पर्जन्यः पावनोऽनिलः अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुलभसिद्धः शत्रुदिच्छत्रुतापनः न्यग्रोधोदुम्बरो श्वसश्चारुरान्द्रनिषूदनः सहस्रार्जि सप्तजिह्वः सप्तेधा सप्तवाहनः अमृतिरनघ्यो चिन्त्यो भयकृद्भयनाशनः अनुर्भ्रुवस्कुचस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वाधृतस्वास्व प्राग्वंशो वंशवर्धनः भारभूत्कथितो योगी योगिशस्सर्वकामदः आश्रमश्रमणश्यामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होर्य प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतबुद्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्ययः
स्वस्ति दत् स्वस्ति कृ स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोर कुंडली चक्री विक्रमयुर्जित शासनः शब्दातिगत शब्दसः अक्रूरप्रेषलो दक्षो दक्षिणशमिणो वरः विद्वत्तमो वितभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तशिर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्याधिशो दिशः अनादिभूर्वो लक्ष्मीः रुचिराङ्गदः जननो जनजन्माधिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजागरः ऊर्ध्वगत्सत्पदाचार प्राणप्रणवपणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः पूर्वस्वस्तरुस्तारत् सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभुर्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नादय एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा क्षितीश पापनाशनः शङ्खबृन्नन्दकी चक्री शारङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खबृन्नन्दकी चक्री शारङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम नमः इति. जय श्री कृष्ण ताई. जय श्री कृष्ण. छान